महात्यागी। आसीत् पूर्वं कश्चन महात्मा, सः सर्वसङ्गपरित्यागी इति ख्यातः। धनादिषु अल्पा अपि आसक्तिः न आसीत् तस्य। जनाः भक्त्या फलादिकं धनादिकं च तस्मै अर्पयन्ति स्म। सः महात्मा तु साङ्केतिकरूपेण एकं फलं स्वीकृत्य अन्यत् सर्वं दरिद्रेभ्यः वितरति स्म। तस्य ख्यातिः सर्वत्र प्रसृता आसीत्। कदाचित् प्रयाणावसरे सः किञ्चन नगरं प्राप्नोत्। तत्र आसीत् कश्चन विख्यातः श्रेष्ठी। नगरमार्गेण गच्छतः महात्मनः अभिमुखम् आगतः श्रेष्ठी महात्मानं दृष्ट्वा तस्य पादौ अस्पृशत्। झटिति एव महात्मा अपि श्रेष्ठिनः पादौ अस्पृशत्। एतस्य दर्शनात् श्रेष्ठी महत् आश्चर्यं प्राप्नोत्। सः महात्मानम् अपृच्छत्, श्रीमन्, किमर्थं भवता मम पादौ स्पृष्टौ इति। तदा महात्मा प्रतिप्रश्नम् अकरोत्, भवता किमर्थं मम पादौ स्पृष्टौ इति। श्रेष्ठी अवदत्, भवान् अस्ति सर्वसङ्गपरित्यागी, मातापितृसङ्गे अपि नास्ति भवतः आसक्तिः, अतः भवान् अस्ति महात्यागी इति। महात्यागी तु भवान् एव, न तु अहम् इति शान्ततया अवदत् महात्मा। अहं तु वृत्त्या अस्मि वणिक्, एतादृशः अहं कथं त्यागी भवेयम् इति अपृच्छत् श्रेष्ठी। तदा महात्मा अवदत्, मया तु लौकिकयोः मातापित्रोः सङ्गः परित्यक्तः, किन्तु भवता तु जगतः पित्रोः एव सङ्गः परित्यक्तः, अतः एव महात्यागी भवान् एव, न तु अहम् इति। एतत् श्रुत्वा लज्जां प्राप्तवान् श्रेष्ठी स्वस्य दोषम् अङ्गीकृत्य महात्मनः अनुयायी जातः।